अभिवादे अहमस्मि नारायण दत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे आदौ प्रमुखाः वार्ताः। राज्यसभार्थं 10 राज्यसम्बद्धानि 37 संख्याकानि आसनानि अभिलक्ष्य निर्वाचनं जायेत अद्य। तावदेतदर्थं 26 सदस्याः तु निर्विरोधेन एव सन्ति निर्वाचिताः। 11 आसनार्थम् अद्य अनुष्ठितं भवेत् मतदानम्। संसदः सदनद्वये अद्य महत्वपूर्ण संसदीय कार्य जातमस्ति सूचीबद्धम्। वित्तमन्त्रिपदासीना निर्मला सीतारामन्वर्या राज्यसभायाम् अद्य विनियोग विधेयकस्य विषये विचार प्रस्तावम् उपस्थापयेत्। लोकसभायां तावत् रेलमन्त्रालयस्य कृषिमन्त्रालयस्य च अनुदान सम्बद्धासु याचनासु चर्चा अस्ति सूचीबद्धा। केरला समपुदुचेरी प्रदेशेषु विधानसभा निर्वाचनमुद्दिश्य नामाङ्कन प्रपूरणस्य प्रक्रिया अद्य प्रभृति। 3 प्रदेशेषु एप्रिल मासस्य 9 दिनाङ्के स्यात् मतदानम्। पश्चिम बंगाल राज्यार्थं विधानसभा निर्वाचन सम्बद्धयोः दिनाङ्कयोः घोषणायाः अनन्तरं निर्वाचनायोगस्य महत्वपूर्णः निर्णयः। निर्वाचनायोगेन पश्चिम बंगाल राज्यस्य मुख्य सचिवः गृहसचिवः च पदात् अपसारितौ। ईराने इस्राएल देशयोः मध्ये संघर्षः अनारतं जायमानः। संघर्षः अधुना 17 दिनावधिकः संवृत्तः। इस्राएल देशेन उक्तम् ईरान देशे आक्रमणार्थं सहस्रशः लक्ष्याणि साम्प्रतमपि सन्ति सृष्टानि। अपरत्र ईरान देशेन सदर्जनमस्ति ख्यापितम्। न अन्ये देशा भवेयुः एतस्मिन् संघर्षे कथमपि सहभागिनः इति। क्रीडावार्तासु वर्ल्ड बॉक्सिंग फ्यूचर्स कप इत्याख्यायां मुष्टिक्रीडा समन्वितायां प्रथितायां प्रतियोगितायां भारतस्य उत्कृष्टं प्रदर्शनम्। भारतेन अत्र आहत्य 5 पदकानि सन्ति प्राप्तानि। चन्द्रिका पुजारी इत्यसौ जितवती स्वर्णपदकम्। साम्प्रतं वार्ताः विस्तृतीकृताः। राज्यसभार्थं 10 राज्यसम्बद्धानि 37 संख्याकानि आसनानि अभिलक्ष्य निर्वाचनम् अद्य जायेत। तावदेतदर्थं 26 सदस्याः तु निर्विरोधेन एव सन्ति निर्वाचिताः। परम् अद्य 11 आसनार्थम् अनुष्ठितं भवेत् राज्यसभायां मतदानम् इति अवधातव्यतथ्यम्। संसदः अर्थसङ्कल्पसत्रावधौ अद्य सदनद्वये महत्वपूर्ण संसदीय कार्य जातं सूचीबद्धमस्ति। तावत् लोकसभा राज्यसभयोः तत्र समुपवेशनं प्रश्नकालात् आरभेत, यत्र सांसदाः विभिन्नमन्त्रालयेभ्यः तावत् सम्बद्धानि प्रकरणानि यानि सन्ति तत्सम्बद्धेभ्यः प्रकरणेभ्यः उत्तराणि तावत् एतस्य उत्तराणां तत्र याचनां करिष्यन्ति। अपरत्र वित्तमन्त्रिपदासीना निर्मला सीतारामन्वर्या राज्यसभायाम् अद्य विनियोग विधेयकस्य विषये विचारप्रस्तावम् उपस्थापयेत्। लोकसभायां तावत् रेलमन्त्रालयस्य कृषिमन्त्रालयस्य च अनुदानसम्बद्धासु याचनासु अपि चर्चा तत्र सूचीबद्धा अस्ति। निर्वाचनायोगेन असम, केरल, पुदुचेरी, तमिलनाडु, पश्चिम बंगाल इत्येतेषु प्रदेशेषु विधानसभा निर्वाचनाय दिनाङ्काः घोषिताः सन्ति। घोषणाक्रमे विज्ञापितम् अभवत् यत् एकस्मिन्नेव चरणे असम, केरल, पुदुचेरी प्रदेशेषु एप्रिल मासस्य 9 दिनाङ्के मतदानम् अनुष्ठीयेत। तमिलनाडु राज्ये अपि एकस्मिन्नेव चरणे एप्रिल मासस्य 23 दिनाङ्के मतदानं जायेत। पश्चिम बंगाल राज्ये तावत् एप्रिल मासस्य 23 दिनाङ्कयोः नाम तत्र आहत्य चरणद्वये मतदानं नियतं जातमस्ति। एतस्य समग्रस्य अपि निर्वाचनस्य मतगणना मे मासिके 4 दिनाङ्के स्यात् इत्यपि सहैव उद्घुष्टं जातम्। केरला समपुदुचेरी प्रदेशेषु विधानसभा निर्वाचनमुद्दिश्य नामाङ्कन प्रपूरणस्य प्रक्रिया अद्य प्रभृति तत्र आरब्धा अस्ति। 3 प्रदेशेषु एप्रिल मासस्य 9 दिनाङ्के मतदानं स्यात् इति उद्घुष्टमेव।
पश्चिमबंगालराज्यार्थं विधानसभा निर्वाचनसम्बद्धयोः दिनाङ्कयोः घोषणायाः अनन्तरमेव निर्वाचनायोगस्य महीयान् निर्णयः प्रख्यापितं गतः। निर्वाचनायोगेन तावत् पश्चिमबंगालराज्यस्य मुख्यसचिवः गृहसचिवः च पदात् अपसारितौ स्तः। मुख्य निर्वाचनायुक्तः ज्ञानेश्वर कुमारः सूचितवान् यत् आयोगसम्बद्धाः सर्वे अनुप्रयोगाः एकस्मिन् पटले ECI-NET इत्यत्र एव उपलब्धाः स्युः, येन सामान्यजनतार्थं प्रत्याशिभ्यः च सारल्येन सूचनाः लभेरन्। Initiative has been that all the applications of Election Commission of India now are under one app which is applicable on mobile, available on mobile, and it is called as ECI-NET. All the necessary information across all the stakeholders is available, whether it is your EPIC card, whether it is your polling station, whether it is about the candidate, whether it is about the affidavits of the candidate, whether it is about the progress of polling which is taking place, or whether it is about counting. There shall be 100% webcasting to ensure transparency in each and every polling station. मुख्य निर्वाचनायुक्तः निर्वाचनस्य प्रक्रिया स्पष्टा सरला च भवेत् इत्येतदर्थम् अवदत् यत् विगतेषु 12 मासेषु निर्वाचनायोगेन निर्वाचनानि अतोपि अधिकतराणि स्पष्टतराणि विधातुं 30तः अधिकनवीनयोजनाः आरब्धाः सन्ति, यासाम् उद्देश्यं मतदातॄणाम् अनुभवं सुखदं विधातुं निर्वाचनानि च सर्वेभ्यः अधिकतराणि सुलभानि प्रभावपराणि च कर्तुम् अस्ति। During the recent 12 months, the Election Commission of India has taken more than 30 new initiatives to ensure that elections are more transparent. The experience to the electors is much more pleasant, and all the stakeholders get all the necessary information as soon as possible. लोकसभाध्यक्षम् ओम बिरला इत्येतं विरुध्य लोकसभायाम् अचिरादेव अविश्वासप्रस्तावस्य निरसनात् पश्चात् प्रधानमन्त्री नरेन्द्र मोदी पत्रं विलिख्य स्वप्रसन्नतां प्रकटितवान्। प्रधानमन्त्री अनुसारेण लोकसभाध्यक्षस्य विरुद्धम् आनीतः प्रस्तावः तु नैजस्वार्थाहङ्कारमात्रेण आसीत् प्रपूरितः। प्रधानमन्त्रिणा सारतः एतत् समग्रमपि प्रकरणं राजनीतिकं कुकृत्यम् इति निरूपितवान्। अथ अन्ततः लोकसभाध्यक्षविरुद्धं सदने आनीतः प्रस्तावः निरस्तः एव इति निध्याय प्रधानमन्त्रिणा स्वपत्रमाध्यमेन सदनसदस्याः सर्वे वर्धापिताः। प्रधानमन्त्री लोकसभाध्यक्षस्य ओम बिरला वर्यस्य अविश्वासप्रस्तावसमये विहितस्य वक्तव्यस्य अपि विशेषतः प्रशंसां विहितवान्। केन्द्रीय गृह सहकारिता मंत्री अमित शाह ह्यः असम प्रवासक्रमे गुवाहाटी नगरस्य प्राग्ज्योतिषपुर चिकित्सकीय महाविद्यालये असम प्रशासनस्य विभिन्न विकास परियोजनानां च लोकार्पणं तत्र कृतवान्। ततः सो वेटनरी प्राङ्गणे खानापारा इत्यत्र आयोजितं युवशक्ति समारोहमपि सम्बोधितवान्। साम्प्रतं देशे नक्सलवादः समाप्तप्रायः इति दृढं वक्तुं शक्यम्। केन्द्रीय गृहमन्त्री अमित शाहः पूर्वतः एव उद्घोषितवान् अस्ति यत् ऐषमः मार्चमासस्य 31 दिनाङ्कं यावत् नक्सलवादस्य आमूलं समापनं विधास्यते इति। एतद् विशिष्टमेव लक्ष्यं निध्याय सद्यः एव बीजापुरस्य नक्सलदुष्प्रभावितक्षेत्रे अभिनवस्य एकस्य सुरक्षाशिबिरविशेषस्य स्थापना जाता। बीजापुरस्य फरसेगढ़ इत्याख्यस्य आरक्षिस्थात्रस्य बड़े गुण्डेम इत्येतस्मिन् स्थले स्थापितस्य सुरक्षाशिबिरस्य वस्तुतः एतत् क्षेत्रसम्बद्धस्य नक्सलवादस्य उपशमनार्थं विशिष्टा भूमिका इति सबलमुच्यमानमस्ति। एतस्य सुरक्षाशिबिरस्य स्थापनरूपा उपलब्धिः न केवलं सुरक्षादृष्ट्या प्रत्युत अत्यन्तं महत्वपूर्णा अपितु क्षेत्रीयविकासदृशा अपि वैशिष्ट्यमावहति। अवधातव्यमस्ति यत् गतवर्षद्वयात् अधुना यावत् 37 संख्याकानां नवीन सुरक्षाशिबिराणां स्थापना जाता। 55,900 संख्याकाः माओवादिनां पुनर्वासः जातः, अथ 34,200 संख्याकाः माओवादिनः संघर्षक्रमे व्यापादिताः अपि सन्ति। एतत् सर्वं समेत्य 84,100 संख्याकाः माओवादिनः सुरक्षाबलानां प्रभाविकार्यजातानुष्ठाने निगडिताः अपि जाताः। समग्रतः एवं शिबिराणां स्थापनेन न केवलं माओवादिनां कार्यजातविरुद्धं प्रभावि नियन्त्रणमेव अवाप्तं स्यात्, प्रत्युत तत्तत् सम्बद्धक्षेत्रेषु स्थायि श्रान्तेः युगानुकूलविकासस्य च वातावरणं विनिर्मितं स्यात् इति अवधेयांशविशेषः। धर्मनाम्ना जायमानं पशुबलिम् अवरोद्धुं विधिव्यवस्थायाः परिवर्तनाय विहितया याचिकया उच्चतमन्यायालय पक्षतः केन्द्रप्रशासनाय
अचिरादेव संसूचनमागतमस्ति। उच्चतमन्यायालयेन केन्द्रप्रशासनं 4 सप्ताहावधौ एतदुत्तरप्रदानार्थमुक्तम्। याचिकायाम् अनेकमन्दिरेषु धार्मिकानुष्ठानत्वेन पशुबलिपरम्परायाः उल्लेखनं विहितम्। याचिकाकर्त्रा पशुक्रूरता निषेधाधिनियमस्य 28तमानुच्छेदस्य संशोधनाय अध्यर्थितमस्ति। प्रधानमन्त्रिणः नरेन्द्रमोदिनः सङ्कल्पं साधयन् संस्कृतिमन्त्रालयः ज्ञानभारतम् इति योजनां पूर्वतः प्रवर्तयन् अस्ति। एतस्य उद्देश्यं भारतस्य दुर्लभ्यानां प्राचीनपाण्डुलिपीनां संरक्षणम्, आङ्किकीकरणम्, अध्ययनम्, अनुसन्धानाय च प्रापणमस्ति। AI ग्लोबल इम्पैक्ट समिट इत्येतदस्मिन् विशिष्टे वैश्विके सम्मेलने ज्ञानभारतसम्बद्धाभिः प्रदर्शनीभिः जनाः विशेषतः आकृष्टाः अपि जाताः आसन्। पाण्डुलिपि संरक्षणे, तदध्ययने च AI इत्येतस्य नाम कृत्रिमबुद्धिमत्तायाः महतीं भूमिकां वीक्ष्य दर्शकाः, वैश्विकनेतारः, युवानः अपि चकिताः अभवन्। एतस्मिन् सन्दर्भे संस्कृतिमन्त्रालयस्य सचिवः विवेकाग्रवालः उक्तवान् यत् साम्प्रतम् एतेन प्राचीनज्ञानेन युवकान् संयोक्तुं संस्कृतिमन्त्रालयः विशेषतः कार्यं करोति इति। ऐतिहासिके आध्यात्मिके च काञ्चेत्याख्ये नगरे अचिरादेव 63तमस्य अखिल भारतीय शास्त्रोत्सवस्य भव्यम् उद्घाटनं ततः सफलं समापनं च जातम्। नवदिल्लीस्थितस्य केन्द्रीय संस्कृत विश्वविद्यालयस्य अथ श्रीचन्द्रशेखरेन्द्र सरस्वती विश्वमहाविद्यालयस्य संयुक्ते तत्त्वावधाने आयोजिते एतस्मिन् 4 दिवसीये शास्त्रोत्सव महाकुम्भे भारतस्य विभिन्नेभ्यः भागेभ्यः भूयोऽपि सहस्रं विद्वांसः अथ छात्राः सम्मिलिताः अभवन्। विविधशास्त्रेषु कृतभूरिश्रमैः छात्रैः विशिष्य स्वप्रतिभां प्रदर्श्य संस्कृत भविष्यं सर्वथा सुरक्षितम् इति सन्देशः अखिल जगत् समक्षं पुरस्कृतः। अत्र महोत्सवे तावत् श्रीकाञ्ची कामकोटिपीठाधीश्वरः जगद्गुरुः स्वामी श्रीशङ्कर विजयेन्द्र सरस्वतीवर्यः संस्कृतसम्बद्धं निजविचारं विशिष्य प्रकाशितवान्। असौ उक्तवान् यत् संस्कृतस्य प्रचाराय मन्दिरेषु अपि संस्कृतसमाचारस्य प्रसारणं जायेत। सार्वजनिकस्थानेषु, सूचनापट्टेषु च क्षेत्रीयभाषाभिः सहैव संस्कृतस्य अपि अनिवार्यतः प्रयोग भवेदिति। स्वसम्बोधनक्रमे असौ प्रधानमन्त्रिणः अथ शिक्षामन्त्रालयस्य च संस्कृतं प्रति समर्पणभावम् अपि श्लाघितवान्। ईराने इस्राएल संयुक्त राज्य अमेरिका देशानां मध्ये संघर्षः नारतं जायमानः अस्ति। संघर्षः अधुना 17 दिनावधिकः संवृत्तः। तावत् इस्राएल देशीय सेनया उक्तं यत् ईरान लेबनान क्षेत्रयोः संघर्षकालः इतोपि वर्धेत, अतः प्रतिदिनम् आक्रमणार्थं सहस्रशः नवीनानि लक्ष्याणि प्राप्यन्ते इति। अपरत्र संयुक्त राज्य अमेरिका देशस्य राष्ट्रपतिः ईरान देशस्य तैलकेन्द्रे खार्गद्वीपे आक्रमणार्थं तर्जनं विहितवान्। ईरान देशेन अपि सतर्जनं ख्यापितमस्ति। एतस्मिन् संघर्षे अन्य देशाः कथमपि सहभागिनः न भवेयुः इति। वर्ल्ड बॉक्सिंग फ्यूचर्स कप इत्याख्यायां मुष्टिक्रीडा समन्वितायां प्रथितायां प्रतियोगितायां भारतस्य उत्कृष्टं प्रदर्शनं दृष्टिगतम् अभवत्। भारतेन अत्र आहत्य 5 पदकानि प्राप्तानि सन्ति। तत्र विशेषतः चन्द्रिका पुजारी इत्यसौ स्वर्णपदकं जितवती। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।